इस स्तोत्र को पूरा सुन लो, बहुत अधिक शक्ति है। गणेश कृपा है, इसीलिए आप सुन पा रहे हैं। इस गणेश स्तुति की रचना स्वयं मुनि जड़भरत ने की है। इस स्तुति से प्रसन्न होकर भगवान गणेश प्रकट होकर फलश्रुति में वर्णन करते हैं, तुम्हारे द्वारा रचित यह मेरा स्तोत्र योग और शांति प्रदान करने वाला तथा मुझे अत्यंत प्रिय होगा। जो जो इच्छा स्तोत्र का पाठ करने वाला करेगा मैं उसे अवश्य दूंगा। जो इसे श्रद्धा से सुनेगा उसके साथ भी यही होगा। इतना कहकर गणनाथ अंतर्धान हो गए। वह मुनि वही भक्ति में स्थिर रहे। इसे नित्य सुनो और सिद्ध कर लो। सोचिए इसकी सिद्धि से जीवन में क्या दुर्लभ रह जाएगा। ऐसे रहस्यमय दिव्य और गुप्त स्तोत्र हम आपके लिए लेकर आते रहते हैं, इसीलिए चैनल को सब्सक्राइब अवश्य कीजिएगा। वीडियो को अंत तक अवश्य देखें और वीडियो के अंत में गणेशाय नमः कमेंट करना न भूलें। ऐसे रहस्यमय और दिव्य स्तोत्र अपने संबंधी जनों से शेयर अवश्य करें, यह पुण्य का कार्य है। आइए सुनते हैं जड़भरत कृता श्री गणेश स्तुति। ओम अथ जड़भरत कृता श्री गणेश स्तुतिः। नमः शांति स्वरूपाय शांतिदाय कृपालवे विघ्नेशाय नमस्तुभ्यं हेरम्बाय नमो नमः। सिद्धेः पते च तद्दात्रे भक्तानां भयभञ्जन भक्तिप्रियाय वै तुभ्यं भक्तभक्ताय ते नमः। बुद्धेः पते धियो दात्रे सर्वविद्याकलात्मने ज्ञानरूप प्रकाशाय गणेशाय नमो नमः। मूषकारूढ वै तुभ्यं चतुर्बाहुधराय च स्वानन्दवासिने देव वक्रतुण्डाय ते नमः। नानाविहारयुक्ताय अनन्तरूपाय ते नमः। अमेयाय सदा योग शान्तिस्थाय नमो नमः। धन्योऽहं कृतकृत्योऽहं येन दृष्टो गजाननः। वेदादौ गोचरो यन्न कृपया सहसागतः। मया किं ते कृतं देव दर्शनार्थं किमागतः। भक्त्या समन्न किञ्चित् ते प्रियं ज्ञातं मयाधुना। भक्त्या त्वां हृदि सन्ध्यायन् संस्थितो जडवत् प्रभो। त्वमेव मोहितो भक्त्या मम सन्निधिगः कृतः। अहो भक्तिः समं किञ्चिन्नैव दृष्टं न च श्रुतं। यया त्वं शान्तियोगस्थो मोहितः सहसागतः। त्वदीयांश समुत्पन्नं सकलं ब्रह्मनायक। किं ददामि गणेशान येन तुष्टो भविष्यसि। अतस्त्वान्नमनं कुर्वे देहोऽयं ते निवेदितः। वरं देहि महाबाहो येन तृप्तो भवाम्यहम्। भक्तिं दृढां त्वच्चरणे व्यभिचार विवर्जितां। देहि नाथ दया सिन्धो नान्यत् याजे कदाचन। एवमुक्त्वा गणाध्यक्षं ननाम स पुनः पुनः। प्रेम्णा ननर्त योगीन्द्रस्तमुवाच गणाधिपः। गणेश उवाच, भविता सुदृढा भक्तिर्मम ते मुनिसत्तम। व्यभिचार विहीना ते न चाङ्गिरस संशयः। त्वया कृतमिदं स्तोत्रं मदीयं योगशान्तिदं। भविष्यति महाभाग मम प्रीतिकरं परं। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठकः। शृणुयात्तस्य तद्वच्च भविष्यति न संशयः। एवमुक्त्वान्तदर्धेऽसौ गणनाथः प्रजापते। समुनिर्भक्तिसंयुक्तो भवत्तत्रैव संस्थितः। अन्ते गणेशरूपोऽसौ जातो योगीन्द्रसत्तमः। गुहा तत्र प्रसिद्धा वै वर्ततेऽद्य महामुनेः। नमः शान्तिस्वरूपाय शान्तिदाय कृपालवे विघ्नेशाय नमस्तुभ्यं हेरम्बाय नमो नमः। सिद्धेः पते च तद्दात्रे भक्तानां भयभञ्जन भक्तिप्रियाय वै तुभ्यं भक्तभक्ताय ते नमः। बुद्धेः पते धियो दात्रे सर्वविद्याकलात्मने ज्ञानरूप प्रकाशाय गणेशाय नमो नमः। मूषकारूढ वै तुभ्यं चतुर्बाहुधराय च स्वानन्दवासिने देव वक्रतुण्डाय ते नमः। नानाविहारयुक्ताय अनन्तरूपाय ते नमः। अमेयाय सदा योग शान्तिस्थाय नमो नमः। धन्योऽहं कृतकृत्योऽहं येन दृष्टो गजाननः। वेदादौ गोचरो यन्न कृपया सहसागतः। मया किं ते कृतं देव दर्शनार्थं किमागतः। भक्त्या समन्न किञ्चित्ते प्रियं ज्ञातं मयाधुना। भक्त्या त्वां हृदि सन्ध्यायन् संस्थितो जडवत् प्रभो। त्वमेव मोहितो भक्त्या मम सन्निधिगः कृतः। अहो भक्तिः समं किञ्चिन्नैव दृष्टं न च श्रुतम्। यया त्वं शान्तियोगस्थो मोहितः सहसागतः। त्वदीयांश समुत्पन्नं सकलं ब्रह्मनायक। किं ददामि गणेशान येन तुष्टो भविष्यसि। अतस्त्वान्नमनं कुर्वे देहोऽयं ते निवेदितः। वरं देहि महाबाहो येन तृप्तो भवाम्यहम्। भक्तिं दृढां त्वच्चरणे व्यभिचार विवर्जितां देहि नाथ दया सिन्धो नान्यत् याजे कदाचन। एवमुक्त्वा गणाध्यक्षं ननाम स पुनः पुनः। प्रेम्णा ननर्त योगीन्द्रस्तमुवाच गणाधिपः। गणेश उवाच, भविता सुदृढा भक्तिर्मम ते मुनिसत्तम। व्यभिचार विहीना ते न चाङ्गिरस संशयः। त्वया कृतमिदं स्तोत्रं मदीयं योगशान्तिदं। भविष्यति महाभाग मम प्रीतिकरं परम्। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठकः। शृणुयात्तस्य तद्वच्च भविष्यति न संशयः। एवमुक्त्वान्तदर्धेऽसौ गणनाथः प्रजापते। समुनिर्भक्तिसंयुक्तो भवत्तत्रैव संस्थितः। अन्ते गणेशरूपोऽसौ जातो योगीन्द्रसत्तमः। गुहा तत्र प्रसिद्धा वै वर्ततेऽद्य महामुनेः। नमः शान्तिस्वरूपाय शान्तिदाय कृपालवे। विघ्नेशाय नमस्तुभ्यं हेरम्बाय नमो नमः। सिद्धेः पते च तद्दात्रे भक्तानां भयभञ्जन। भक्तिप्रियाय वै तुभ्यं भक्तभक्ताय ते नमः। बुद्धेः पते धियो दात्रे सर्वविद्याकलात्मने। ज्ञानरूपप्रकाशाय गणेशाय नमो नमः। मूषकारूढ वै तुभ्यं चतुर्बाहुधराय च। स्वानन्दवासिने देव वक्रतुण्डाय ते नमः। नानाविहारयुक्ताय अनन्तरूपाय ते नमः। अमेयाय सदा योग शान्तिस्थाय नमो नमः। धन्योऽहं कृतकृत्योऽहं येन दृष्टो गजाननः। वेदादौ गोचरो यन्न कृपया सहसागतः। मया किं ते कृतं देव दर्शनार्थं किमागतः। भक्त्या समन्न किञ्चित्ते प्रियं ज्ञातं मयाधुना। भक्त्या त्वां हृदि सन्ध्यायन् संस्थितो जडवत् प्रभो। त्वमेव मोहितो भक्त्या मम सन्निधिगः कृतः। अहो भक्तिः समं किञ्चिन्नैव दृष्टं न च श्रुतम्। यया त्वं शान्तियोगस्थो मोहितः सहसागतः। त्वदीयांश समुत्पन्नं सकलं ब्रह्मनायक। किं ददामि गणेशान येन तुष्टो भविष्यसि। अतस्त्वान्नमनं कुर्वे देहोऽयं ते निवेदितः। वरं देहि महाबाहो येन तृप्तो भवाम्यहम्। भक्तिं दृढां त्वच्चरणे व्यभिचार विवर्जितां देहि नाथ दया सिन्धो नान्यत् याजे कदाचन। एवमुक्त्वा गणाध्यक्षं ननाम स पुनः पुनः। प्रेम्णा ननर्त योगीन्द्रस्तमुवाच गणाधिपः। गणेश उवाच, भविता सुदृढा भक्तिर्मम ते मुनिसत्तम। व्यभिचार विहीना ते न चाङ्गिरस संशयः। त्वया कृतमिदं स्तोत्रं मदीयं योगशान्तिदं। भविष्यति महाभाग मम प्रीतिकरं परम्। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठकः। शृणुयात्तस्य तद्वच्च भविष्यति न संशयः। एवमुक्त्वान्तदर्धेऽसौ गणनाथः प्रजापते। समुनिर्भक्तिसंयुक्तो भवत्तत्रैव संस्थितः। अन्ते गणेशरूपोऽसौ जातो योगीन्द्रसत्तमः। गुहा तत्र प्रसिद्धा वै वर्ततेऽद्य महामुनेः। नमः शान्ति स्वरूपाय शान्तिदाय कृपालवे विघ्नेशाय नमस्तुभ्यं हेरम्बाय नमो नमः। सिद्धेः पते च तद्दात्रे भक्तानां भयभञ्जन भक्तिप्रियाय वै तुभ्यं भक्तभक्ताय ते नमः। बुद्धेः पते धियो दात्रे सर्वविद्याकलात्मने ज्ञानरूप प्रकाशाय गणेशाय नमो नमः। मूषकारूढ वै तुभ्यं चतुर्बाहुधराय च स्वानन्दवासिने देव वक्रतुण्डाय ते नमः। नानाविहारयुक्ताय अनन्तरूपाय ते नमः। अमेयाय सदा योग शान्तिस्थाय नमो नमः। धन्योऽहं कृतकृत्योऽहं येन दृष्टो गजाननः वेदादौ गोचरोऽयन्न कृपया सहसागतः। मया किं ते कृतं देव दर्शनार्थं किमागतः भक्त्या समन्न किञ्चित्ते प्रियं ज्ञातं मयाधुना। भक्त्या त्वां हृदि सन्ध्यायन् संस्थितो जडवत् प्रभो त्वमेव मोहितो भक्त्या मम सन्निधिगः कृतः। अहो भक्तिः समं किञ्चिन्नैव दृष्टं न च श्रुतं यया त्वं शान्तियोगस्थो मोहितः सहसागतः। त्वदीयांश समुत्पन्नं सकलं ब्रह्मनायक किं ददामि गणेशान येन तुष्टो भविष्यसि। अतस्त्वान्नमनं कुर्वे देहोऽयं ते निवेदितः वरं देहि महाबाहो येन तृप्तो भवाम्यहम्। भक्तिं दृढां त्वच्चरणे व्यभिचार विवर्जितां देहि नाथ दया सिन्धो नान्यत् याचे कदाचन। एवमुक्त्वा गणाध्यक्षं ननाम स पुनः पुनः प्रेम्णा ननर्त योगीन्द्रस्तमुवाच गणाधिपः। गणेश उवाच भविता सुदृढा भक्तिर्मम ते मुनिसत्तम व्यभिचार विहीना ते न चाङ्गिरस संशयः। त्वया कृतमिदं स्तोत्रं मदीयं योगशान्तिदं भविष्यति महाभाग मम प्रीतिकरं परम्। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठकः शृणुयात्तस्य तद्वच्च भविष्यति न संशयः। एवमुक्त्वान्तदर्धेऽसौ गणनाथः प्रजापते समुनिर्भक्तिसंयुक्तो भवत्तत्रैव संस्थितः। अन्ते गणेशरूपोऽसौ जातो योगीन्द्रसत्तमः गुहा तत्र प्रसिद्धा वै वर्ततेऽद्य महामुनेः। नमः शान्तिस्वरूपाय शान्तिदाय कृपालवे विघ्नेशाय नमस्तुभ्यं हेरम्बाय नमो नमः। सिद्धेः पते च तद्दात्रे भक्तानां भयभञ्जन भक्तिप्रियाय वै तुभ्यं भक्तभक्ताय ते नमः। बुद्धेः पते धियो दात्रे सर्वविद्याकलात्मने ज्ञानरूप प्रकाशाय गणेशाय नमो नमः। मूषकारूढ वै तुभ्यं चतुर्बाहुधराय च स्वानन्दवासिने देव वक्रतुण्डाय ते नमः। नानाविहारयुक्ताय अनन्तरूपाय ते नमः। अमेयाय सदा योग शान्तिस्थाय नमो नमः। धन्योऽहं कृतकृत्योऽहं येन दृष्टो गजाननः वेदादौ गोचरोऽयन्न कृपया सहसागतः। मया किं ते कृतं देव दर्शनार्थं किमागतः भक्त्या समन्न किञ्चित्ते प्रियं ज्ञातं मयाधुना। भक्त्या त्वां हृदि सन्ध्यायन् संस्थितो जडवत् प्रभो त्वमेव मोहितो भक्त्या मम सन्निधिगः कृतः। अहो भक्तिः समं किञ्चिन्नैव दृष्टं न च श्रुतं यया त्वं शान्तियोगस्थो मोहितः सहसागतः। त्वदीयांश समुत्पन्नं सकलं ब्रह्मनायक किं ददामि गणेशान येन तुष्टो भविष्यसि। अतस्त्वान्नमनं कुर्वे देहोऽयं ते निवेदितः वरं देहि महाबाहो येन तृप्तो भवाम्यहम्। भक्तिं दृढां त्वच्चरणे व्यभिचार विवर्जितां देहि नाथ दया सिन्धो नान्यत् याचे कदाचन। एवमुक्त्वा गणाध्यक्षं ननाम स पुनः पुनः। प्रेम्णा ननर्त योगीन्द्रस्तमुवाच गणाधिपः। गणेश उवाच, भविता सुदृढा भक्तिर्मम ते मुनिसत्तम, व्यभिचार विहीना ते न चाङ्गिरस संशयः। त्वया कृतमिदं स्तोत्रं मदीयं योगशान्तिदं, भविष्यति महाभाग मम प्रीतिकरं परम्। यं यमिच्छति तं तं वै दास्यामि स्तोत्रपाठकः, शृणुयात्तस्य तद्वच्च भविष्यति न संशयः। एवमुक्त्वान्तदर्धेऽसौ गणनाथः प्रजापते, समुनिर्भक्तिसंयुक्तो भवत्तत्रैव संस्थितः। अन्ते गणेशरूपोऽसौ जातो योगीन्द्रसत्तमः, गुहा तत्र प्रसिद्धा वै वर्ततेऽद्य महामुनेः। ॐ जडभरतकृता श्रीगणेशस्तुतिः।